करणीयः अस्माभिः इदानीं समयस्य माने सीमाबद्धता इव क्रियते। तत्र 5 निमेषाभ्यन्तरे एव अस्माकं पूर्वरङ्गः, तदनन्तरं 5 निमेषाभ्यन्तरे एव वैदिकमङ्गलाचरणं पाठः। प्रशान्तमहला महोदयानां स्वागतं। 5 निमेषाभ्यन्तरे अस्माकं प्रमोद मिश्रवर्याणामेव स्वागताभिभाषणं। ततः 5 निमेषात्मक भविष्यति व्याख्यानम् आचार्य हरिकृष्ण सत्पथी महोदयानां साक्षात् एव 4:20 इत्यतः प्रारभेष्यति अस्माकं यद् व्याख्यानं वर्तते। अस्तु मन्यः, इदानीम् अहम् अनुरुन्धे दुर्गाशरण रथ महोदयाः इदानीं तु उत्तराखण्डे अस्माकं परिसरे तिष्ठन्ति। ते सम्प्रार्थ्यन्ते यत् वैदिक मङ्गलेन अस्माकं कार्यविघ्नं दूरीकुर्वन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। वाजिनां वाजो वतुहक्षो अस्मान् रेतस्सिक्तममृतं बलाय विश्वे देवा अभियत्सं बभूवस्तन्माधिनोतु परजयाधनेन वाज्यहं वाजिनस्योपहूत उपहूतस्य भक्षयामि वाजे वाजीभूयासम्। अध्यवोचदधिवक्ता प्रथमो दैव्यो हृषक अहेगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यो धराचीः परासु असौ यस्ताम्रो अरुण उत बभ्रस्सु मङ्गलः ये चैनग्नो रुद्रा अभितो दिक्षसरिताः सहस्रसो वैशाग्नो हेळयीमहे। हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अभिमान्याः महर्षि वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः आचार्याः भारतमातुः योग्यपुत्रेषु अन्यतमाः विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः आचार्याः हरिकृष्ण सत्पथी महोदयाः, येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति। भवन्तः सर्वे जानन्ति ते कार्यक्रमस्य प्रारम्भे अस्माकं समेषां कृते आशीर्वचनं प्रयच्छन्ति, अपि च अस्य कार्यक्रमस्य उद्देश्यं रहस्यं बीजं च प्रकटयन्ति। इति हेतुः कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः नतिततिः विनिवेदयामि, तेषाम् अत्र स्वागतं करोमि। पुनश्च अपरे ये भवन्ति अस्माकम् आचार्याः कविकोकिलाः विद्वत्तल्लजाः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः, येषां कण्ठे साक्षात् सरस्वती विराजते, भवन्तः प्रतिरविवासरं शृण्वन्ति। झटित्येव श्लोकान् विरचय्य उपस्थितानां समेषां ते स्वागतं कुर्वन्ति। ते भवन्ति अस्माकं समेषां पूजनीयाः गुरुचरणाः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः, तेषामपि अत्र अहं स्वागतं करोमि, तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः, वस्तुतः ते भवन्ति छात्रवत्सलाः, छात्राणां कृते दत्तप्राणाः, छात्राणां कथम् उपकारः भविष्यति अस्मिन् विषये ते सदैव यतमानाः सन्ति। ते भवन्ति आशु कवयः, प्रसिद्धाः आलङ्कारिकाः बुद्धेश्वर षडङ्गी महोदयाः, तेषाम् अत्र अहं स्वागतं करोमि। ते सदैव नूतनं विषयम् आनीय अत्र उपस्थापयन्ति, इति हेतुः ते भवन्ति स्वागतयोग्याः। अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थम् उत्तराखण्डतः ये इदानीं वैदिकमङ्गलाचरणं कृतवन्तः ते भवन्ति आचार्याः दुर्गाशरण रथ महोदयाः, तेषामपि अत्र अहं स्वागतं करोमि। महदिदं सौभाग्यम् अद्य अस्मिन् कार्यक्रमे ये आधारपुरुषरूपेण राराजन्ते ते भवन्ति अस्माकं समेषां स्नेहधन्याः अनुजकल्पाः लक्ष्मीकान्त षडङ्गी महोदयाः। ते पूर्व मेदिनीपुर स्थिते योगदा सत्संग पाल्पाड़ा महाविद्यालये संस्कृत विभागे कार्यरताः सन्ति। यथा भवन्तः श्रुतवन्तः अस्माकं समन्वयक महोदयाः उक्तवन्तः,
संस्कृतस्य प्रचारार्थं प्रसारार्थं ते दत्तप्राणाः भवन्ति। तेषां महाविद्यालये ते बहूनां कार्यक्रमाणाम् आयोजनं कुर्वन्ति इति हेतोः ते अत्र स्वागतयोग्याः। अद्य ते अस्मिन् कार्यक्रमे ते भवन्ति अस्माकं आधारपुरुषाः। तेषाम् अद्य आलोच्य विषयः वर्तते भारतीय ज्ञान परंपरा दृष्ट्या कालिदास कृतिस्थ गृहस्थाश्रम प्रसंगः। यतोहि ते भवन्ति साहित्यिकाः इति हेतोः कालिदासस्य कृतौ कथं तत्र गृहस्थाश्रमस्य वर्णनं प्राप्यते अस्मिन् विषये ते अद्य आलोचनं करिष्यन्ति इति हेतोः व्यासश्री परिवार पक्षतः तेषामपि अहं स्वागतं करोमि अत्र। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोद चन्द्र मिश्र महोदयान् ते अत्र उपस्थितानां समेषाम् आनुष्ठानिकरूपेण स्वागतं कुर्वन्ति इति। आचार्यः। चतुर्मुख मुखं भोज वनहंस वधर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परमवन्दनीयाः अध्यक्षपादाः व्यासश्री परिवारस्य अस्माकं सर्वेषां मार्गदर्शकाः विश्वविख्याताः वाग्मिनः आचार्याः हरे कृष्ण शतपथि महाभागाः उपस्थिताः सर्वे विद्वद्धौरेयाः अस्माकं परमं सौभाग्यं यत् एवं भूतेन अनुष्ठानेन साकं वयं सम्मिलिता भवामः। यस्य अनुष्ठानस्य अध्यक्षपादाः येषां नाम श्रवणमात्रेण सर्वे विद्वांसः तं नमन्ति झटित्येव। अरे आचार्यः हरे कृष्ण शतपथि महोदयाः सम्प्रति अत्र सन्ति। नाम श्रवणमात्रेण प्रणामं कुर्वन्ति विद्वत्तल्लजाः समग्रस्य विश्वस्य। अतः तेषाम् आचार्याणां हरे कृष्ण शतपथि महाभागानां आदौ वयं स्वागतं कुर्मः। नाम श्रवणमात्रेण जङ्नमन्ति बुधोत्तमः सादरं स्वागतं तेषां श्रीहरे कृष्ण धीमताम्। एवं भूतानां अध्यक्षपादानां आशीर्वादं अवश्यं वयं प्राप्नुमः प्राप्स्यामश्च। ततः परं वयं पश्यामः निरवच्छिन्नतया एतद्यत् अनुष्ठानं प्रवर्तते तत्र मुख्य कारणभूताः भवन्ति समन्वयकाः बुद्धेश्वर षडङ्गिनः। तेषां न वर्तते दिनं न वा रात्रिः अहर्निशं ते जतन्ते। कथम एवं भूतस्य कार्यक्रमस्य पूर्णता स्यात् तदर्थं कार्यक्रमोऽयं प्रति रविवासरं अस्माकं आनन्दवर्धको भवति। अतः तेषां समन्वयकवर्याणां सम्प्रति वयं स्वागतं कुर्मः। व्यासश्री सुषमावृद्ध्यै जे जतन्ते त्वहर्निशं सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां। पश्यामश्च वयम् अत्र संयोजक रूपेण वर्तन्ते प्रशांत कुमार महला महोदयः, येषाम् अनुपस्थितिं दृष्ट्वा वयं कदाचित् दुःखिताः भवामः। तेषाम् अद्य संयोजकानां वयं स्वागतं कुर्मः। श्री प्रशांत कुमाराणां योजकानां विपश्चितां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। पुनश्च वयं पश्यामः अत्र जे आधार पुरुषाः सन्ति ते जोगदा सत्संग पालापड़ा महाविद्यालये अध्यापकाः भवन्ति श्रीमन्तः लक्ष्मीकान्त षडङ्गिनः। तेषामपि वयं स्वागतं कुर्मः। कालिदास कृतिस्थ गृहस्थाश्रम प्रसंगे
ते अद्य संबोधयिष्यन्ति। वन्दनीय कालिदासस्य नामश्रवण मात्रेण सर्वेषां विदुषां हृदये अपूर्वा काचित् आनंद लहरी समुदेति। जतः कालिदासः नाम भारतम। भारतम इति कथनानन्तरं यदि संस्कृतस्य कोऽपि कविः आदौ समायाति तदा सर्वेषां कवीनां वन्दनीयः महाकविः कालिदासः। अतः तादृशस्य महाकवेः कृतीनां स्वरूपं तत्र गृहस्थाश्रम स्वरूपं च वयं अद्य श्रोष्यामः। अतः आधारपुरुषाणां लक्ष्मीकान्त षडङ्गिनां वयं स्वागतं कुर्मः। जोगदास सत्संग पालापाड़ा महाविद्यालयस्य अध्यापकवर्याणां जे सुमधुरतया एवं भूतं महनीयं कार्यक्रमं अद्य उपस्थापयिष्यन्ति। जोगदास सत्संग पालापाड़ां विद्यानिकेतने लसतां स्वागतं कुर्वे लक्ष्मीकान्त षडङ्गिनां। वयं पश्यामः अनेके विद्वांसः अत्र सन्ति। समग्र देशस्य केचित् वैदेशिकाः अपि संगताः भवन्ति। अतः सभायां मधुरा तेषां समुपस्थित्या नो चेत् तथा माधुर्यं नागच्छेत्। अतः सभेयं मधुराजेषां योगदानान् मनीषिणां सादरं स्वागतं तेषां धीधन्यानां विपस्थितां। सर्वेषां उपस्थितानां विद्वत्प्रवराणाम् अन्येषां च वयं स्वागतं कुर्मः। स्वतन्त्रतया अद्य स्वागतं करिष्यामः। वयं गृहे उषित्वा एवं ज्ञानामृतं पिबामः, आनन्दिताश्च भवामः। तत्र कारणभूताः ये सन्ति। एवं भूत व्यासश्री कार्यक्रमे अनेके कारणभूताः भवन्ति, जान् वयं न पश्यामः, येषां नामानि अपि न शृण्मः, किन्तु तेषां योगदानेन अयं कार्यक्रमः अस्माकं ज्ञानामृतपान कार्यक्रमः पूर्णतामेति। यथा यदा वयं पिञ्जं संयोजयामः, स्विच ऑन कुर्मः, तदा अस्मान् ये अनेन कार्यक्रमेण सह संयोजयन्ति तेपि तत्र तिष्ठन्ति कुत्रचित्। पुनश्च एवं भूतस्य समग्रस्य कार्यक्रमस्य जे मुद्रणं कृत्वा रेकर्डिंग कृत्वा स्थापयन्ति। यदा कदा वा भवतां इच्छा स्यात् अमुके कार्यक्रमे कः विषयः आसीत्, कीदृशश्च आसीत् अयं विषयः, तत् श्रोतुं भवन्तः समर्थाः भविष्यन्ति। परन्तु तादृशं सङ्गणककार्यं ये कुर्वन्ति ते दृश्यात् दूरे सन्ति। पुनश्च अत्र व्यासश्री पीठे राउरकेलायां ये विद्वान् महोदयाः सन्ति, अस्मिन् कार्यक्रमे संलग्नाः सन्तः इमं कार्यक्रमं रुचिरं विधातुं यतन्ते, तेषां सर्वेषां कृते अद्य एकेन पद्येन वयं स्वागतं कुर्मः। ज्ञानामृतं पाययितुं व्यासश्रीः क्षमते निशम्। ज्ञानामृतं पाययितुं व्यासश्रीः केवलं क्षमते। समग्र धरणी तले वयं पश्यामः। अभिनवं अभिनवं विषयं नीत्वा समायाति इदम् अनुष्ठानं प्रति रविवासरं। कदाचित् दर्शनस्य, कदाचित् ग्रहमण्डल्याः, कदाचित् साहित्यस्य, कदाचित् अन्येषां महनीयानां ग्रन्थानां कस्मिन् विषये कदा आगमिष्यति कोऽपि न जानाति। परन्तु एवं कश्चित् विषयः समायाति, कदाचित् उपनिषदामपि वयं तेन ज्ञानामृतं पिबामः। पाययति अनुष्ठानमिदं। ज्ञानामृतं पाययितुं व्यासश्रीः क्षमते निशम्। अतः तत्रस्थ विदुषां जनानां स्वागतं मुदा। अतः तत्रस्थाः ये विद्वांसः संलग्नाः सन्ति, तत्र कंप्यूटर कार्यक्रमे भवतु अथवा अपरस्मिन् कार्यक्रमे अस्तु, ये सर्वे विद्वांसः अत्र संलग्नाः सन्ति कार्यक्रमस्य पूर्णता विधानार्थं, तेषां सर्वेषां कृते वयं स्वागतं कुर्मः।
ज्ञानामृतं पाययितुं व्यासश्रीः क्षमते निशम् अतस्तत्रस्थ विदुषां जनानां स्वागतं मुदा। जयतु भारतं जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवन्तः सम्यक् अत्र उपस्थापितवन्तः। कालिदासो जने जने कंठे कंठे संस्कृतम्, अर्थात भारतवर्षं नाम कालिदासः, कालिदास नाम संस्कृतं, कालिदासं विहाय संस्कृतं विहाय भारतस्य स्थितिः नास्ति। अतः कालिदासस्य विषये भवन्तः सम्यक्तया अत्र स्वल्पीयकालेन उक्तवन्तः। अपि च अत्र उपस्थितानां समेषाम् अत्र भवन्तः स्वागतं कृतवन्तः इति हेतोः व्यासश्री परिवारपक्षतः पुनः एकवारं भवतां कृते साधुवादं व्याहरामि। अस्तु, इदानीम् अस्माकम् आचार्याः सभापतयः अस्माभिः सह संयोजिताः सन्ति। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् सभापति महोदयान् कृपया ते अस्माकं समेषां कृते आशीर्वचनं प्रयच्छन्तु। आचार्याः। सर्वेभ्यः नमो नमः। प्रशांत महला महोदयाः भवद्भ्यः धन्यवादाः। बुद्धेश्वर षडंगी महोदयाः अत्र उपस्थिताः। इतः पूर्वम् अस्माकं सर्वेषां मार्गदर्शकाः साहित्य विभागस्य प्रचंड विद्वांसः आलंकारिकाः प्रमोदचंद्र मिश्र महोदयाः सर्वेभ्यः स्वागतं कृतवन्तः निवेदितवन्तः। अद्य अस्माकं परमं सौभाग्यं यत् भारतीय ज्ञान परंपरायां जः एकः महत्वपूर्णः विषयः तं विषयम् आधारीकृत्य इदम् आलोचनाचक्रं प्रचलिष्यति। भवन्तः सर्वे जानन्ति मानवजीवनं चतुर्भिः आश्रमैः एव विभक्तं भवति। एकः शैशवाश्रमः वा ब्रह्मचर्याश्रमः, द्वितीयः अस्माकं गृहस्थाश्रमः, तृतीयः अस्माकं वानप्रस्थाश्रमः, चतुर्थः सन्यासाश्रमः। और आश्रम धर्म अस्माकं न केवलं ज्ञान परंपरायाः अपितु सर्वेषु शास्त्रेषु एव मुख्य रूपेण वर्णितः अस्ति। यथा वेदेषु आश्रम धर्म परंपरायाः वर्णनम् अस्माभिः प्राप्यते, उपनिषत्सु प्राप्यते, तथा शास्त्रान्तरेषु रामायणे महाभारते धर्मशास्त्रेषु उक्तं यत् मानव जीवनस्य ये चत्वारः आश्रमाः तेषु मुख्यः सर्वोत्कृष्टः आश्रमः भवति गृहस्थाश्रमः। कुतः गृहस्थाश्रमद्वारा वयम् अस्माकं जीवनस्य सफलतामेव प्राप्तुं समर्थाः भविष्यामः। भगवतः अस्मान् धराधाम प्रति प्रेषणार्थम् अस्माकं प्रेषणार्थं भगवतः मनसि यत् लक्ष्यमस्ति तस्य लक्ष्यस्य परिपूरणार्थं केवलम् आश्रम धर्मः पर्याप्तः भवति। एतदर्थं देवी भागवते यदा व्यासस्य पुत्रः शुकः विवाहं न कृत्वा साक्षात् ब्रह्मचर्याश्रमात् सन्यासधर्मम् एव अवलम्बितुम् अभिललास, तस्मिन् समये व्यासः उक्तवान्। व्यासशुकयोः यत् कथोपकथनं विद्यते तत्र गृहस्थाश्रमस्य का प्रासंगिकता, गृहस्थाश्रमस्य का आवश्यकता इति विषये व्यासः शुकमेव उद्बोधितवान्। शुकः प्रथमतः एव गृहस्थाश्रमस्य परिपन्थी आसीत्, किन्तु व्यासस्य जुक्तयः एवमासन् येन प्रकारेण शुकः उद्बुद्धः सञ्जातः, प्रेरितः सञ्जातः। अतः एकस्याः परम्परायाः अनुसारेण
व्यासस्य वचनेन प्रेरितः शुकः एव गृहस्थाश्रममपि कृतवान्। कालिदासस्य विषये सम्प्रति महला महोदयः उक्तवान् यत् कालिदासः न केवलं भारतवर्षे अपितु समग्र विश्वे एव प्रसिद्धः भवति। सः केवलं महाकविः न भवति, सः भवति विश्वकविः। विश्वकविः एतदर्थं भवति समग्र विश्वे तस्य लोकप्रियता विद्यते। पुनः कालिदासस्य साहित्ये या विचारधारा विद्यते सा विचारधारा एव वैश्विकी विचारधारा। सा विचारधारा सार्वजनीन विचारधारा एव भवति। कालिदासेन उपमा कालिदासस्य भारवेरर्थगौरवम्। उपमालङ्कार प्रयोगे कालिदासस्य एव पाण्डित्यं सर्वविदितं। किन्तु उपमा अलङ्कारस्य प्रयोगसमये शकुन्तलायाः रूपवर्णन प्रसङ्गे भवतु, दुष्यन्त शकुन्तलयोः मिलन प्रसङ्गे भवतु, वा रघुवंशीय राजानां तत्र शौर्यवर्णना प्रसङ्गे भवतु, यदा कालिदासः उपमालङ्कारस्य उपस्थापनं करोति, उपमालङ्कारः नाम तत्र उपमेयः उपमानम् उभयमेव भविष्यति। अतः उपमानानां यदा प्रयोगं करोति तदा कालिदासः एवं भूतानाम् उपमानानां प्रयोगं करोति येषाम् उपमानानां समग्र विश्वे ग्रहणीयता विद्यते, आदरणीयता विद्यते। अतः एतदर्थं कालिदासः भवति विश्वकविः। अधर किशलय रागः, किशलयः एव सर्वत्र आदृतः भवति। कालिदासः सर्वे कवयः वेदानाम्, उपनिषदाम् अथवा रामायण महाभारत प्रभृतीनां शास्त्राणां मध्ये यत् वर्णनम् अस्ति तद् आधारीकृत्य एव स्वकीय काव्यकवितानां रचनां कुर्वन्ति। एतेषु ग्रन्थेषु वेदादिषु ग्रन्थेषु मया उक्तम् आश्रमधर्मस्य महत्त्वं प्रतिपादितम्। अतः कालिदास प्रभृतयः कवयः तामेव परम्पराम् आधारीकृत्य कदाचित् भारतीय ज्ञान विज्ञान परम्परातः ते विच्युताः न भवन्ति। कालिदासादीनां कवीनां दृष्ट्यापि महाकाव्यानां तदेव अन्तःस्वरः मानव जीवनं सम्पूर्णं भवतु। आश्रम चतुष्टय युक्तं सत् रमणीयं पदुमयं ग्रहणीयं स्पृहणीयं च भवतु इति मनसि निधाय रघुवंशीय नृपतीनां यदा वर्णनं क्रियते तस्मिन् समये सः कथयति ते तु गृहस्थाश्रम रमणीयाः एव राजानः आसन्। शैशवे भ्यस्तविद्यानां, यौवने विषयिषीणां, वार्धक्ये मुनिवृत्तीनां, योगेनान्ते तनुत्यजाम् इति आश्रम चतुष्टयस्य वर्णना रघुवंशे महाकविना कालिदासेन एव कृता। अतः ज्ञायते यत् सर्वेषां कृते आश्रम चतुष्टयं बाध्यतामूलकं, विशेषतः गृहस्थाश्रमः, यस्मिन् आश्रमे स्थित्वा मनुष्यः स्वकीय मानविकतायाः परिचयं प्रदातुमेव शक्नोति। यद्यपि अभिज्ञानशाकुन्तले कण्वः एकः सन्यासी आसीत्, सः आश्रमे एव वसतिं कृतवान्। सः विवाहितः नासीत्, तथापि तस्य गृहस्थाश्रमस्य कृते महान् आदरभावः आसीत्। सः अरण्यवासी आसीत्, किन्तु यत्र ये गृहस्थाश्रमे वर्तमानाः आसन् तेषां कृते तेषां महान् सम्मानभावः आसीत्। स्नेहात् अरण्यौकसः शकुन्तला कथं गृहस्थाश्रमं गत्वा दुष्यन्तेन सार्धं विवाहं कृत्वा इमां तत्र भगवतः अनादिकालतः एव प्रवहमानां सृष्टिं कथं सा संवर्धयिष्यति, तदर्थं कण्वस्य एव चिन्ता आसीत्।
एतदर्थं दुष्यन्तेन सार्धं शकुन्तलायाः विवाहं कारयित्वा कदा अहम् आगमिष्यामि हे पितः। यदा शकुन्तला पृच्छति पतिगृह गमन समये कथयति नहि सम्प्रति नागन्तव्यं दौशन्तीमप्रतिहतं तनयं प्रसूय तत्सन्निवेशित धुरेण स एव भर्त्रा शान्त्यै करिष्यति पदं पुनराश्रमेऽस्मिन्। यदा दुष्यन्तेन सार्धं विवाहानन्तरं दौशन्तेः अर्थात् भरतस्य वा एकस्य सुयोग्यतम दायादस्य जन्म भविष्यति। तदनन्तरं तस्य ब्रह्मचर्याश्रमानन्तरं पुनः तस्यापि गृहस्थाश्रमे अभिषेकः स्यात्, राज्याभिषेकः अपि स्यात्। तत्सन्निवेशित धुरेण एकाकिनी नागच्छ। मम कन्यके शकुन्तले वनचोत्सना एव भवति शकुन्तला। तत्सन्निवेशित धुरेण सहैव भर्त्रा, भर्त्रा सह एव पुनः अस्मिन् आश्रमे। अहं तु एकाकी अस्मि। कण्वः कथयति तथापि सर्वेषां कृते गृहस्थाश्रम परिपालनार्थं कालिदासेन यः उपदेशः अभिज्ञानशाकुन्तले प्रदत्तः, रघुवंशे प्रदत्तः, कुमारसम्भवे प्रदत्तः, सः अद्वितीयः, सः एव सर्वदा न केवलं भारतवर्षे अपितु समग्र विश्वे एव ग्रहणीयः भवति। सम्प्रति गृहस्थाश्रमात् दूरे भवितुं केचन युवानः युवत्यः युवतयः चिन्तयन्ति। केषांचित् देशानां युवकाः ते विवाहं कर्तुं नेच्छन्ति, ते गृहस्थाश्रमस्य परिपालनं कर्तुं नेच्छन्ति। इयमेव चिन्ता न केवलं भारतवर्षस्य चिन्ता परन्तु विश्वस्य एव चिन्ता भवति। केचन देशाः सन्ति यत्र लोकसंख्यानां जनसंख्यायाः द्रुतमेव ह्रासः भवति। कुतः? जनानां गृहस्थाश्रमं प्रति आदरभावः न विद्यते। सम्प्रत्यपि भारतवर्षे तादृशी चिन्ता प्रखरा भवति। यद्यपि केनचित् प्रकारेण गृहस्थाश्रमस्य परिपालनार्थं बाध्यबाधकतया युवानः नियोजिताः वा युवतयः नियोजिताः, तथापि संपूर्णरूपेण गृहस्थाश्रमस्य परिपालनं न कुर्वन्ति। तदर्थं तु किं भवति? न भारतवर्षस्य या सृष्टेः धारा, सा धारा अपि कदाचित् व्याहता भवति। एतदर्थम् अद्य यः विषयः विद्यते, न केवलम् एकः पुरुषः किमपि कर्तुं समर्थः भवति। शिवः शक्त्या युक्तः यदि भवति शक्तः प्रभवतु, न चेदेवं देव न खलु कुशलः स्पन्दितुमपि। यः पत्निकः सः किमपि पूजा कार्यं यज्ञ कार्यं कर्तुं न समर्थः। यः पुत्रिकः सः अपि किमपि तत्र शुभ कार्यं सम्पादयितुम् असमर्थः भवति इति अस्माकं परम्परा, अस्माकं विश्वासः विद्यते। एतदर्थं गृहस्थाश्रमस्य कृते महान् आदरभावः अस्माकं शास्त्रेषु, अस्माकं परम्परायां प्रदर्शितः। अतः केवलं लक्ष्मी किमपि कार्यं कर्तुं समर्था न भवति यदि कान्तः न भवति, यदि स्वामी न भवति, नारायणः न भवति। अद्य अस्माकं परमं सौभाग्यं यः आधारपुरुषरूपेण अद्य विद्यते, सः न केवलं लक्ष्मी, सः एव लक्ष्मीकान्तः। सः एकाङ्गविशिष्टः न भवति, षडङ्गविशिष्टः, अर्थात् सम्पूर्णरूपेण एकः सफलः सामर्थ्ययुक्तः गृहस्थः एव भवति। सः लक्ष्मीकान्तः षडङ्गी। अतः लक्ष्मीकान्तः मम आदरणीयः शिष्यः, मम आदरणीयः छात्रः। सम्प्रति सः अध्यापनं करोति जोगदा महाविद्यालये। महान् अध्यापकः, ज्ञानी अध्यापकः, परिश्रमी अध्यापकः। बहुवारं तस्य महाविद्यालयस्य कृते मया गतं। तत्रत्याः छात्राः अतीव शृङ्खलिताः। तत्रत्यः यः अध्यक्षः अस्ति सोऽपि अतीव परिश्रमी, अतीव विद्वान्। ते
तेषां तु महाविद्यालयः एकः आश्रमः, यस्मिन् आश्रमे ब्रह्मचर्याश्रमः अस्ति, गृहस्थाश्रमः अस्ति, सन्यासाश्रमः अस्ति, वानप्रस्थाश्रमः अपि अस्ति। अतः उपयुक्त विषयस्य विवेचनार्थम् उपयुक्त आधार पुरुषस्य चयनं बुद्धेश्वरेण कृतं, प्रशान्त महला महोदयेन कृतं। भवद्भ्यः सर्वेभ्यः मम शुभकामनाः, अभिनन्दनं विनिवेदयामि। अद्य ये विद्यन्ते अत्र बहवः एव अत्र योगदानं कुर्वन्ति। व्यासश्री परिवार पक्षतः एवं भूतः यः कार्यक्रमः प्रचलति, सः कार्यक्रमः न केवलं ये योगदानं कुर्वन्ति तेषां कृते लाभदायकः, अपि तु परवर्तिनि काले यूट्यूब मध्ये ये अपि पश्यन्ति, बहवः पश्यन्ति, लक्षाधिकाः। अस्माकं तु निरवच्छिन्नतया एव एतादृशः कार्यक्रमः प्रचलति, सर्वे लाभान्विताः भवन्ति। अतः तेभ्यः सर्वेभ्यः ये विद्वांसः अद्य संयुक्ताः तेभ्यः सर्वेभ्यः पुनरेकवारम् अहम् अभिनन्दनं करोमि। ये वरिष्ठाः तेभ्यः एव सर्वेभ्यः अस्माकं सम्मानभावः प्रदर्श्यते। ते तु अस्माकं मार्गदर्शकाः, ते तु अस्माकं कृते सर्वदा आशीर्वादं प्रयच्छन्ति। व्यासश्री परिवारस्य कृते ये कनिष्ठाः अनुसन्धातारः विद्यार्थिनः विद्यन्ते, तेषां बहु शिक्षणीयम् अस्ति अस्मात् आलोचनाचक्रात्। ते बहुसंख्यया एव योगदानं कुर्वन्ति च। तेभ्यः सर्वेभ्यः मम शुभाकांक्षाः, शुभाशीर्वादं तत्र प्रदाय पुनः अन्ये सर्वेभ्यः एव मम कृतज्ञतां विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। वयं कृतकृत्याः आचार्याः यथा भवन्तः सम्यक् उक्तवन्तः, चतुर्षु आश्रमेषु गृहस्थाश्रम कथं श्रेष्ठः अस्मिन् विषये कालिदासः तस्य अभिज्ञानशकुन्तलम् इति नाटके प्रतिपादयति। जानति एव गृहिणी पदं जीवतय वामाकुलस्याधयः। कन्यायाः तत्र पति गृहे किं किं कर्तव्यं भवति अस्मिन् प्रसंगे तत्र यः उपदेशः तत्र महर्षिणा प्रदत्त तत् स उपदेशः अस्माकं समेषां कृते अविस्मरणीयः। शुश्रूषस्व गुरुन् कुरु प्रिय सखी वृत्तिं सपत्नी जने एवं प्रकारेण यः उपदेशः वर्तते, स उपदेश अस्माकं गृहस्थाश्रमीणां कृते तत्र महान् उपकारकः इत्यत्र नास्ति सन्देहस्य लेशः। अस्मिन् विषये स्वल्पीयकालेन भवन्तः कालिदासस्य गृहस्थाश्रमे कः उपदेशः अस्मिन् विषये भवन्तः उक्तवन्तः इति हेतोः व्यासश्री परिवार पक्षतः पुनः एकवारं भवतां कृते अहं साधुवादं कृतज्ञतां विनिवेदयामि। अस्तु, इदानीं प्रकृतम् अनुसराम। अद्य भवन्तः जानन्ति अस्माकम् आधारपुरुषाः सन्ति लक्ष्मीकान्तषडङ्गी महोदयः। ते तु भवन्ति साहित्यिकाः। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् आधारपुरुषान् तेषां विषयम् उपस्थापयन्तु इति। आचार्य। नमो नमः सर्वेभ्यः। त्वमादिदेवा पुरुष पुराण स्तोमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्जमोऽग्नि वरुण शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य व्यासायन ट्रस्ट द्वारा परिचालितस्य व्यासश्री शतज्ञानदीप व्याख्यानमालायाः सभापतयः अस्मदीयाः गुरवः
संस्कृत शिरोमणयः आचार्याः शतपथी महाशयाः विख्यात संस्कृत विद्वांसः अस्मदीया गुरवोऽपि आचार्याः मिश्रमणयः अस्य कार्यक्रमस्य संयोजकाः नायककल्पः आचार्याः प्रशान्तकुमार मोहला महाशयाः कार्यक्रमस्य अस्य पुरोधाः ज्येष्ठभ्रातृकल्पः समन्वयकाः आचार्य बुद्धेश्वर षडंगी महाशयाः तथा च समुपस्थिताः मान्याः विद्वांसः देववाणी समुपासकाः श्रद्धाभाजनाः छात्राः छात्राश्च भारतीय ज्ञान परंपराम उपजीव्य कालिदास कृतिस्थ गृहस्थाश्रम प्रसंगः एकं विश्लेषणम् इति प्रसंगे किंचित वक्तुं सुयोग प्रदायकानां व्यासायन ट्रस्ट कर्मकर्तॄणां निकटे अहं मम कार्तज्ञतां विनिवेदयामि। विदन्तेव विपश्चितः अस्माकं भारतीय ज्ञान परंपरा खलु अतीव महनीया। अत्र सामाजिक समानता प्रेम भ्रातृत्वादीनां सद्भावः दरीदृश्यते। तत्रापि भारतीय ज्ञान परंपरायाम् अस्यां संस्कृत साहित्यम् एव आधारभूतम् अस्ति, यत्र प्राचीन दर्शन नैतिकता विज्ञानादीनां विशाल भाण्डागारः विद्यते। इयं ज्ञान परंपरा व्यवस्थापनायाः सिद्धान्तं समुत्पादयति, येन कस्यापि संगठनस्य समाजस्य च सिद्धान्तं विज्ञातुम् इयं परंपरा सहायकः स्यात्। इयं ज्ञानं परंपरा वेदोपनिषत् श्रुतिशास्त्रादिभिः विविधेषु विषयेषु अर्थव्यवस्था नेतृत्व संसाधन व्यवस्थापनादीन् विस्तृत रूपेण प्रस्तौति। किंच यत्र शिक्षा आत्मनः समुन्नतये चरित्र निर्माणाय समाज कल्याणाय च अलंग भवेत् अत्र साधुच्यते सा विद्या जा विमुक्तये। किंच विद्यया मृतमश्नुते इत्यादयः। सम्प्रति भारतीय ज्ञान परंपरा आधुनिक विज्ञानेन सह संमिल्य विभिन्न समस्या व्यवस्थापना स्थिरता सामग्रिक कल्याणादीनां व्यावहारिक समाधानं संसाधयति। अस्याः परंपरायाः अवलोकनं प्रयोगस्य तर्कस्य च उपरि आधारित वैज्ञानिक पद्धतिं दर्शनेन आध्यात्मिकतया च सह एकत्रीकरोति। साधुच्यते कविवरेण कालिदासेन पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवद्यं सन्तः परीक्षान्यतत् भजते मूढ़ परप्रत्यनेय बुद्धि। सांप्रतिक समाजे पाठ्यक्रमे अपि सर्वत्र एवं भारतीय ज्ञान परंपरायाः एकीकरणेन अंतर्विषयस्य बहिर्विषयस्य च उभयोः ज्ञानयोः वृद्धिः जायते। किंच अनेन भारतस्य समृद्धिं सांस्कृतिकम् ऐतिह्यं च पुनः उज्जीवयितुम् अपि सहाय भवेत्। श्रीमद् भगवद्गीतायां ज्ञानं विज्ञानेन सहित ज्ञानं विज्ञान सहितम् उपास्य अशुभात् मोक्षं प्रति गन्तुं निर्देशः भगवता विहितः। इदं तु ते गुह्यतमं प्रवक्ष्याम्य न सूयवे ज्ञानं विज्ञान सहितं यज्ज्ञात्वा मोक्षसे शुभात्। भारतीय समाजस्य संरचनायां सर्वेषां वर्णानां जीवनकालः चतुर्षु आश्रमेषु विभक्तः। तत्र सामान्यतः जीवेम शरदः शतं शृणुयाम शरदः शतम् इति न्यायेन कथनानुसारं वा मनुष्यस्य जीवनं चतुर्षु ब्रह्मचर्य गृहस्थ वानप्रस्थ संन्यास आश्रम रूपेषु भागेषु विभज्य आचारस्य विशिष्टानां नियमानां विधानं कृतम् अस्ति।
एतान् नियमान् परिपालयन् मानवः शतं वर्षाणि जीवति। 4 लक्ष्याणि यथा अर्थः कामः धर्मः मोक्षः 4 आश्रमेषु क्रमशः प्राप्यन्ते। अनेन प्रकारेण पुरुषार्थः आश्रमः संस्काराश्च एते सर्वे परस्परं सम्बन्धिताः सन्ति। आश्रमधर्माणां सम्यक् अनुपालनेन मनसः निर्मलता पारिवारिक सुखशान्ति लौकिक सुखसौविध्यानि अपि प्राप्यन्ते। एतदर्थम् उच्यते वायुपुराणे आश्रमान् चतुरो हेतान् पूर्वम् अस्थापयत् प्रभुः। मनुष्य जीवनस्य प्रथम भागे विद्याप्राप्तिः, द्वितीय भागे सांसारिक सुख वैभव प्राप्तिः, तृतीय भागे वानप्रस्थाश्रमे निवृत्तिपरक कर्मणां निष्पादनं, चतुर्थे संन्यासाश्रमे धर्मरूप सत्कर्मणां निष्पादनं च मोक्षप्राप्तये अलं भवति। इत्थं मानवः आत्मनः शक्तीनां विकासाय स्वजीवनं 4 विभागेषु विभज्य स्वजीवनकाले एव पुरुषार्थान् साधयति। तत्र 4 आश्रमेषु गृहस्थाश्रमः श्रेष्ठः भवति। उच्यते च सर्वेषामपि चैतेषां वेद स्मृति विधानतः गृहस्थ उच्यते श्रेष्ठः सः त्रिनेतान् बिभर्तिः। संस्कारे अस्मिन् विद्याध्ययनं समाप्य गुरुजनानाम् आज्ञया गुणवत्या सर्वगुणवत्या स्त्रिया सह विवाहं कृत्वा गृहस्थाश्रमे प्रवेशस्य विधानम् अस्ति। अयं संस्कारः पुरुषाय स्त्रिये च द्वाभ्यामपि अत्यन्तं महत्त्वपूर्णः अस्ति। यत्र शरीरयोः विभिन्नतायामपि द्वयोः आत्मा एकः भवति। अतः यथार्थेन उच्यते यदेतद् हृदयं तव तदस्तु हृदयं मम, यदिदं हृदयं मम तदस्तु हृदयं तव इति। स्त्री पुरुषयोः मेलनम् एकः धार्मिक संस्कारः। यत्र कामना वासना प्रवृत्तेः प्रमुखता नास्ति, अपितु सन्तानसूत्रस्य सञ्चालनाय जीवनस्य विधानम् अस्ति। भगवता मनुना स्त्रीलाभस्य उपायस्वरूपम् अष्टविध विवाहस्य विभागं प्रदर्शितं। ब्राह्मो दैवस्तथैवार्षः प्राजापत्यस्तथासुरः गान्धर्वो राक्षसश्चैव पैशाच अष्टमो धमः। वि इति उपसर्गात् बहु धातोः घञ् इति प्रत्यये विवाह इति शब्दस्य निष्पत्तिः भवति, यस्य शाब्दिकः अर्थः उद्भवः दार परिग्रहः परिणयश्च इति। जया प्रक्रियया वधूं वरगृहं नीयते तामेव प्रक्रियां विवाह उद्भवः इति उच्यते। विवाह संतान कामाय प्राकृतिक सुखाय धर्म संपादनाय च भवति। संस्कारस्य अस्य सातिशयं महत्त्वं परिलक्ष्यते। भारतीय ज्ञान परम्परायाम् अस्य वंशस्य अक्षुण्णता निमित्तं सन्तानोत्पत्तिः आवश्यकी। देवपितॄणां पूजनं विवाहेन सम्पन्नं भवति। अस्माकं देशे विवाह श्रेष्ठ स्थानं प्राप्नोति। विवाह नवदम्पतिर्मध्ये नवीनं सम्बन्धं संस्थापयति। एषः एक स्थायी सम्बन्धः भवति। न केवलं विवाह जीवविज्ञानस्य प्रतीकः अस्ति, न केवलं विवाह अपितु ऐश्वर्यतायाश्च प्रतीकमपि उच्यते। अस्मिन् संस्कारे दुष्टतायाः दूरीकरणं सम्भवति। अयं संस्कारः विवाह संस्कारः मनुष्यजीवने एकं महान्तं सामाजिकं परिवर्तनमपि सृजति। अस्मिन् संस्कारे पारस्परिक आत्मसमर्पणस्य भावना निहिता। विवाहे स्त्री पुरुषयोः उभयोः शारीरिक मानसिक बौद्धिक इहलौकिक पारलौकिक आध्यात्मिकतायाश्च उन्नतिः अपि भवति। संस्कारेण अनेन उभयोः मधुरमिलनेन सुखशान्तिप्राप्तिः एव मुख्य उद्देश्यम् अस्ति। प्राचीनकाले शास्त्रविधिम् उत्सृज्य विवाह न जायते, यतः विवाहे विवाहपूर्वसंस्काराणां ब्रह्मचर्यादीनां प्रतिफलनं भवति।
अथर्ववेदे उच्यते ब्रह्मचर्येण कन्या जुबानं विन्दते पतिः। तथैव ब्रह्मचर्यात् संस्कारोत्पन्नयोः स्त्रीपुंसयोः सम्बन्धविशेषः विवाहः भवति। अतः ब्रह्मचर्यानन्तरं व्यक्तिविशेषः विवाहं कृत्वा गृहस्थः भवति। महर्षि मनुः गृहस्थाश्रमस्य महत्त्वं प्रतिपादितं। तेनोक्तं यत् अयम् आश्रम एव समुद्र इव भवति। यथा सर्वाः नद्यः समुद्रं प्रति गच्छन्ति तथैव सर्वेषाम् आश्रमाणां जनाः गृहस्थस्य पार्श्वे आश्रयं प्राप्नुवन्ति। अतएव सर्वेषु आश्रमेषु अस्य गृहस्थाश्रमस्य सर्वाधिकं महत्त्वं विद्यते। यथा नदी नदाः सर्वे सागरे जानति संस्थितिं तथैव श्रमिणः सर्वे गृहस्थे जानति संस्थितिं। प्राचीनकालात् समाजे सत्यपि एवं सुपरिकल्पित व्यवस्थायां सम्प्रति तु गृहस्थाश्रम जीवने जनानां नैकाः समस्याः। यतोहि अधुना नैकाः जनाः गार्हस्थ्य जीवनस्य कर्तव्य रीतिनीति ज्ञान विहीनाः सन्ति। फलस्वरूपं गार्हस्थ्य जीवनं सम्पूर्णं सुखप्रदं सुस्थिरं च न भवति। अपरन्तु प्रतिदिनं समाजे विवाह विच्छेदः, यौतुक समस्या, वधूहत्या, बाल्यविवाह समस्या, बहुविवाह समस्या, पति पत्नी निर्यातना चादयः नैकाः समस्याः संलक्ष्यन्ते। आभिः समस्याभिः क्रमशः सम्प्रति दाम्पत्य जीवनस्य मेरुदण्डः भग्नः इव प्रतीयते। अस्याः समस्यायाः कुप्रभावेण न केवलं जनानां दाम्पत्य जीवनं विनष्टम् अपितु समग्र समाज अपि प्रभावितः भवति। इयं समस्या परम्परा परिवारे, समाजे, नगरे, राज्ये, राष्ट्रे च संलक्ष्यते प्रतिदिनं। न केवलमात्रं प्रत्यक्षरूपेण अपितु दैनन्दिनं संवादपत्र माध्यमेन, बेतारयन्त्र माध्यमेन, दूरदर्शन माध्यमेन, सामाजिक गणमाध्यमेन च इयं समस्याः बहुलभावेन प्रचारिताः भवन्ति। आभिः समस्या परम्पराभिः जनाः सततम् उद्वेगेन कालं यापयन्ति। निरवच्छिन्नम् उद्वेगरहितं न कोऽपि जनः लक्ष्यते, कदाचित् कदापि कुत्रापि वा। तथापि जनाः जीविषन्ति, समस्या समाधाने च यथासाध्यं सचेष्टाः अपि भवन्ति। इयमेव धारा प्रचलति तरां सर्वत्र सर्वदैव। परन्तु समस्या समाधाने किं कर्तव्यं, का वा गतिः, कथं वा इयं समस्या दूरीभूता भविष्यति इति जनानां प्रात्यहिकी चिन्ता। यतोहि साम्प्रतिक काले युवसमाजः अस्मिन् प्रसङ्गे पथभ्रष्ट इव प्रतीयते। अद्य समाजे पवित्रतम विवाह संस्कारः केवलमात्रं गृहस्थजीवनस्य मानदण्डं प्रवेशद्वारं वा न भवति, अपितु इन्द्रियसुखस्य स्वरूपम् अस्ति। एवमपि अयं संस्कारः वंशरक्षायाः माध्यमः न भूत्वा विनोदनस्य, कालक्षेपस्य, स्वार्थसाधनस्य वा उपायः भवति। समाजे प्रायशः युवानः स्वेच्छया एव मातृपितृ परिवार परिजनानाम् अज्ञातेन अगोचरेण वा गान्धर्वरीत्या विवाहं कर्तुम् इच्छन्ति, किंवा विवाहात् पूर्वमपि जीवित सम्बन्धं, यस्य आधुनिकं नाम लिविंग रिलेशन इत्यपि समाश्रयन्ति। परिणामस्वरूपम् अप्राप्त वयस्कः अविवाहित युवकः अपि अद्य पितृत्वम् एति, तादृशी युवती अपि मातृत्वं जाति। सम्प्रति युवानः विवाह बन्धनस्य मुख्यम् उद्देश्यं विस्मरन्ति, स्वशरीरसुखाय गुरुत्वं प्रददति च। फलतः गृहस्थजीवनस्य शृङ्खलां विस्मृत्य मादकद्रव्यसेवनादिभिः उन्मत्ताः सन्तः सामाजिक विशृङ्खलां सृजन्ति। सम्प्रति युवगोष्ठी अनेन कुमार्गेण गत्वा आत्मोन्नतिं विहाय आत्माहुतिं प्रति गच्छति। परिणामस्वरूपम् अद्य जनानां वैवाहिक जीवनं, पारिवारिक जीवनं वा विपर्यस्तम् एति।
अद्य नैकेषां जनानां गार्हस्थ्य जीवनम् अस्थिरमपि भवति। अद्य समाजे विवाह बन्धनेन सह विवाहेन सह वा विवाह विच्छेद इति शब्दोऽपि स्वतः संयोजितः इति अहं मन्ये। यतोहि समाजे अद्य गृहे गृहे एव विवाह विच्छेदस्य पारिवारिक समस्यायाः गृहस्थ जीवने अशान्तेः वा वातावरणं सर्वदा परिलक्ष्यते। अस्य प्रमुख कारणानि उभयोः पतिपत्न्योः अङ्गीकारस्य अभावः, अहङ्कार स्वभावः, अविश्वासः, समर्पणाभावः, पारिवारिक हस्तक्षेपः, संघर्ष मनोभावः, आर्थिक समस्या, स्वेच्छाचारिता, विश्वासघातकता, व्यक्तित्व विषमता प्रभृतयः वा सम्भवन्ति। एभिः कारणैः साम्प्रतिक समाजे विवाह विच्छेदः, ततः वधूहत्या, भ्रूणहत्यादयः अपि जायन्ते। किञ्च समाजे अनेके शिशवः अद्य परिचयविहीनाः, मातृपितृविहीनाः सन्तः अनाथाः अपि भवन्ति। समाजस्य एवंविध परिस्थितौ सम्प्रति अनेके जनाः किंकर्तव्यविमूढाः जायन्ते। केचन जनाः निसंग जीवनम् आश्रयन्ति, निसंगेन जीवनम् अतिबाहितुम् इच्छन्ति। अनेके वैराग्य मार्गम् अवलम्बन्ते, अनेके पुनः मानसिक अवसादग्रस्ताः जायन्ते, अनेके आत्महत्यादिकं मार्गम् अपि आश्रयन्ति, अनेके च मानसिक भारसाम्यविहीनाः अपि भवन्ति। किञ्च अनेके मादकद्रव्यासक्ताः भवन्ति, नैके पुनः बलात्कारादि अपराधादिकं कार्यं समाश्रयन्ति। परन्तु एवंविध परिस्थितौ सफल गार्हस्थ्य जीवनस्य कृते अस्माकं कीदृशः मार्गः अवलम्बनीयः, कया रीत्या कीदृशेन पात्रेण सह कीदृशा कन्यया च विवाह कर्तव्यः, विवाह कदा वा कर्तव्यः, विवाहात् परं स्त्री पुंसयोः कथं स्थातव्यम् इत्यादिषु विषयेषु सम्प्रति बहवः जनाः चिन्तिताः। परन्तु चिन्तामुक्तः सूर्यकरोज्ज्वलः सुप्रभातः कदाचित् कथं कीदृशं वा समागमिष्यति, कदा वा समागमिष्यति इति स्मारं बहवः जनाः न्यायालयादिषु, उच्च न्यायालयादिषु अगणितमानवाः स्थविरत्वं प्राप्य पञ्चत्वलाभाय दिनं गणयन्ति। एवंविध परिस्थितौ संस्कृतशास्त्रसहस्रं, विशेषतः महाकवेः कालिदासस्य काव्यानि खलु अस्माकं परं सुहृत् इव पथनिर्देशकाः भवितुम् अर्हन्ति इति मम आशयः, विबुधानामपि सिद्धान्तः। ततः तत्रैव विद्यन्ते गार्हस्थ्यजीवनस्य समस्या समाधानस्य उपायः, तद्रीतयः नीतयश्च। तेषु कालिदास काव्येषु तत्रापि मेघदूतं कालिदासस्य तथा संस्कृत साहित्यस्य एकम् अभिनव काव्यमस्ति। यत्र कालिदासः जक्ष जक्षिणोः प्रणय वृत्तान्त छलेन विप्रलम्ब श्रृंगार माध्यमेन वर्णयन् गार्हस्थ्याश्रमस्य धैर्य स्थैर्यादिकं गुणं सफल गृहस्थ जीवनाय अलम् इति प्रतिपादयति। अत्र प्रेम वियोगयोः पीडाम् आकांक्षायाः सार्वभौमिक भावरूपेण प्रतिपादितः अस्ति। किञ्च एतत् प्रकृतिं प्रति सम्मानं, भारतीय संस्कृतेः आध्यात्मिकतायाश्च उत्सवः अपि भवति। दुःखस्य सुखस्य सर्वदा एव परिवर्तनं चक्रवत् भविष्यति इति नियतेः नियमं समुपदिशन् जक्षिणीं प्रति जक्षस्य उक्तिः नन्वात्मानं बहु विगणयन् आत्मनैवावलम्बे तत्कल्याणी त्वमपि सुतरां मागमः कातरत्वं कस्यात्यन्तं सुखमुपनतं दुःखमेकां ततो वा नीचैर्गच्छत्युपरि च दशा चक्र नेमि क्रमेण। जुगे जुगे भारतीय संस्कृतिस्तु सद्भावनायाः संभावनायाः सन्देशम् आवहति। नास्ति तत्र नकारात्मकतायाः लेशोऽपि स्थानम्। एतदेव भारतीय ज्ञान परम्परायाः विशेषत्वम्। अस्यां संस्कृतौ प्रतिरात्रेः
अन्तिमे गमनं सुनिश्चितम् अर्थात जीवने अन्धकारस्य दुर्दिनस्य वा गमनम् अवश्यं भावि रात्रिर्गमिष्यति भविष्यति सुप्रभातं भास्वान् उदिष्यति हसिष्यति पद्मजालम्। अतः जक्षिणीं प्रति जक्षस्य यथार्थ उक्तिः सापान्तो मे भुजगशयना उत्थिते साङ्गपाणौ शेषान् मासान् गमय चतुरो लोचने मीलयित्वा पश्चादावां विरह गणितं तं तं आत्माभिलाषं निर्वेख्यावः परिणत शरच्चन्द्रिकासु खपासु। भारतीय ज्ञान परंपरायां एकपतिव्रतस्य च व्यवस्था बहुकालात् पूर्वं विख्याता। भगवान श्रीरामचन्द्रः अत्र प्रकृष्टः दृष्टान्तः। अत्र एकपत्नीव्रतः रामः इति उक्तिः विद्यते। एवमपि भारतीय संस्कृतौ सती नारीणां जन्म जन्मान्तरेपि पूर्वपति लाभ प्रसंगः अत्र प्रसिद्धिः जायते। महाकवि कालिदासः एतदपि प्रमाणयति कुमारसम्भवे अथावमानेन पितुः प्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती सतीजोग विशिष्ट देहा तं जन्मने शैलवधूं प्रपद्ये। साम्प्रतिक समाजे यथा प्रतिपदं केनापि कारणेन पतिपत्न्योर्मध्ये गृहस्थ जीवने विच्छेद जायते तथा तो भारतीय परंपरायां कालिदास साहित्यवान् आसीत्। तदा अपवाद श्रवणेन अविश्वासः नासीत् किंच विरहे अपि प्रेमणः क्षयः नासीत् अपितु अभोगात् वस्तुनः प्रिय वस्तुनः आकांक्षा वृद्धिवशात् प्रेम राशिः जायते। स्नेहा नाहो किमपि विरहे ध्वंसी नस्ते तो भोगात् इष्टे वस्तु निपचित रसाः प्रेम राशि भवन्ति। कालिदासस्य मेघदूते मेघः अपि न केवल मात्रम् एकः दूतः अस्ति अपितु एतादृशः एकः प्रतीकः यः दूरीभूतं भग्न हृदयद्वयं संयोजयितुं समर्थः किंच आशायाः संचारः अपि। यथार्थेन जक्षः संबोधयति संतप्तानां तमसि शरणम्। एवं अन्तिमे अपि जक्षः मेघं विद्युता विप्रयोगं कदापि न भवितुम् आशीष संप्रदाय उक्तवान्। इष्टान् देशान् जलद विचर प्रावृषा संभृत श्री मा भूदेवं क्वचिदपि तते मा भूदेवं क्षणमपि चते विद्युता विप्रयोगः। एवं यदि परिलक्ष्यते वैदिक युगात् आरभ्य इदानीं यावत् गृहस्थाश्रमस्य सातिशयं महत्त्वं प्राचीन शास्त्रेषु सर्वदा एव परिवर्ति। यतो हि देव ऋषि पितृऋणादीनां शोधनाय अयमेव गृहस्थाश्रमः एकमात्रं साधनं विद्यते। लौकिक संस्कृत साहित्य अपि महाकवि कालिदास रचित काव्येषु चतुर्णाम् आश्रमाणां कर्तव्य विषयं महत्त्वं च सातिशयं वर्णितम्। रघुवंश महाकाव्यस्य आदौ कालिदासः रघुवंश्यानां राज्ञं चरित्रं समुपवर्णयन् चतुर्णाम् आश्रमाणां प्रसंगं प्रतिपादयति। शैशवे ध्यस्त विद्यानां यौवने विषयिणां वार्धक्ये मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। अर्थात रघुवंशीय राजानः बाल्यवयसि वेदविद्यायां रताः, यौवने विषयाभिलाषे रताः एवं च वार्धक्ये मुनिवृत्तिम् अवलम्ब्य अन्तिमे समाधि योग मार्गेण शरीरं त्यक्तवन्तः। रघुवंश्यानां नृपाणाम् इदं जीवनचरितं वैदिक युगस्य आश्रम व्यवस्थायाः अनुरूपम् अस्ति। रघुवंश्यानां नृपाणां गृहस्थाश्रमस्य मुख्यम् उद्देश्यम् आसीत् पारलौकिकं सुखं न तु अन्यत् किंचित् किमपि। यतो हि विवाह संस्कारेण पवित्र वंशजः सन्तानः इहलोकस्य परलोकस्य च सुखाय कल्पते इति तेषामपि परम विश्वासः आसीत्। एतदर्थं महाकविना दिलीपमुखेन उच्यते लोकान्तर सुखं पुण्यं तपोदान समुद्भवं सन्तति शुद्ध वंश्या हि परत्रेयः च शर्मणे। एवं च प्रजायै गृहमेधिनां तेषां पत्नीग्रहणस्य मूल उद्देश्यमासीत् पुत्रप्राप्तिः। पुत्रेण एव पितृऋणस्य हि शोधनं सम्भवेत्। उच्यते पुत्रार्थे क्रियते भार्या पुत्रपिंड प्रयोजनम्।
अतः पुत्रस्य अवर्तमाने पितृपुरुषः पिण्डदानाभावात् अनाहारेण कालं यापयन्ति। गृहिणी यथा गृहं भवति तथैव पुत्रोऽपि भवति गृहस्य परमं सुखं। गार्हस्थ्याश्रमे वंशधारा अक्षुण्णा भवति पुत्रद्वारेण एव। उक्तं च शूद्रकेन अपुत्रस्य गृहं शून्यम्। अतः पुत्र एव संसार सुखस्य कारणं भवति। जागयज्ञादि जनितं पुण्यफलं मनुष्याणां परजन्मनि सुखं सम्पादयति, परन्तु जीवन काले भक्ति सेवा शुश्रूषया पुत्र एव पितुः आनन्दस्य कारणं भवति। पुत्र सुखं दृष्ट्वा पितरौ संसार दुःखं विस्मरतः पुत्रान् पराजयं प्राप्योऽपि पिता सर्वदा आनन्दितः भवति। उच्यते सर्वत्र जयमन्विच्छेत् पुत्रात् शिष्यात् पराजयं। स च पुत्रः यथा इह काले तथा परकाले अपि पितृपुरुषाणाम् आनन्दाय भवति। अतः पितृपुरुषाणां ऋणं परिशोधयितुं कामः रघुवंश्या राजानः अपि सततमेव तत्पराः आसन्। अतः राजा दिलीपः आत्मनः पुत्राभावेन पितृपुरुषाणां पिण्डविच्छेद अवस्थाम् अभिलक्ष्य दुःखेन सह कुलगुरुं प्रति आह। नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकाम भुज श्राद्धे शोधा संग्रह तत्पराः। कुमारसम्भव महाकाव्ये अपि पर्वताधिराजस्य हिमालयस्य गुणावली वर्णन प्रसंगे अनुरूपं मतं कालिदासेन समुपन्यस्तं। समानसिंह मेरु सखः पितॄणां कन्यां कुलस्य स्थितये स्थितिज्ञ मेनां मुनीनामपि माननीया मात्मानुरूपां विधिनोपजेमे। अस्यार्थः मर्यादा अभिज्ञ हिमालयः पितॄणां मानसिंह मुनीनामपि माननीयां स्वकुलस्य स्थितये वेदोक्त विधिना परिणतवान्। एवं वंशरक्षाम् अतिरिच्य अपि पुत्र प्रयोजनस्य अन्यतमानि कारणानि सम्भवन्ति। जनाः तारुण्यावस्थायाम् अर्थान् लब्धुं यतन्ते सर्वदा, ततः वार्धक्यावस्थायां पुत्राय गृहभारं समर्प्य स्वयमेव विश्रामम् अभिवाञ्छन्ति। इयं परम्परा भारतीय परम्परा भवति। इयं परम्परा प्राचीनकालादेव भारतीय संस्कृतौ प्रचलिता अस्ति अद्यावधि। एतदपि प्रतिपादयितुम् उच्यते सर्वः कल्ले वयसि जतते लब्धुमर्थान् कुटुम्बी पश्चात् पुत्रैरपहृतभर कल्पते विश्रामाय। यथैव पुत्र प्राप्तये यथार्थ समये पत्नी ग्रहणस्य आवश्यकता विद्यते, तथैव पत्नी सकाशात् सुपुत्र प्राप्तये अपि यथार्थ समयः अपेक्षते। शकुन्तलायाः प्रत्याख्यानानन्तरं दुःखानुतप्तः दुष्यन्तः आह यत् यथार्थ समये बीजवपनेन धरित्री यथा शस्य श्यामला समधिक शस्य उत्पादनाय च सक्षमा भवेत् एवं भूतां सामर्थ्ययुक्तां वसुन्धरां यथा कश्चित् त्यक्त्वा परवर्तिनि काले अनुतप्ता भवति, अहं तथैव शकुन्तलायाः गर्भे आत्मस्वरूप बीजवपनं कृत्वा यदा सा पुत्र सन्तान प्राप्त्यर्थं सामर्थ्यवती जाता तदा तां त्यक्त्वा सम्प्रति अहम् अनुतप्तः भवामि। शकुन्तला प्रत्याख्यानं मम पक्षे कदाचिदपि न समुचितम् आसीत्। संरोपिते अपि आत्मनि धर्मपत्नी त्यक्ता मया नाम कुल प्रतिष्ठा कल्पिष्यमाना महते फलाय वसुन्धरा काल इवोक्त बीजा। एवमपि दुष्यन्तेन उक्तं यत् मम मृत्युः परं वेदोक्त विधान अनुसारेण मम पितृपुरुषान् प्रति कः श्राद्ध तर्पणादिकं समर्पयिष्यति इति चिन्तायाः व्यथितः मम पितृपुरुषः सम्प्रति मद्दत्तेन तर्पणजलेन अश्रुप्रक्षालनं विधाय अवशिष्टं तर्पणजलं पिबन्ति। यथा महाकविर्भाषया अस्मात् परं बत यथा श्रुतिसंभृतानि पुनः कुले निवपनानि नियच्छतीति नूनं प्रसूति विकलेन मया प्रसिक्तं धूताश्रुशेषमुदकं पितरः पिबन्ति। रघुवंश महाकाव्ये महाकवि कालिदासेन श्लोकार्धेन
गार्हस्थ्य जीवनस्य कृते गृहिण्यः उपादेयता सम्यक् रूपेण प्रदर्शिता। तद्यथा गृहिणी सचिव सखी मिथ प्रेयशिष्या ललिते कला विधौ। अतः भारतीय संस्कृतौ विवाहस्तु यज्ञाधिकाराय धर्म संपादनाय च भवति। ब्रह्मचर्याश्रमे ब्रह्मचर्यमिव गृहस्थाश्रमे दाम्पत्यं प्रशंस्यते। न गृहं गृहमित्याहु गृहिणी गृहमुच्यते। गृहस्थाश्रमे सपत्नीकः यज्ञ एव संभवति। पुरुषः पत्न्यां पुत्रं समर्प्य प्रदाय वा पितृऋणात् मुक्तः भवति। परन्तु आदौ एव पुरुषस्य पक्षे कीदृशी कन्या विवाहयोग्या, कन्यायाः पक्षे कीदृशः वरश्च ग्रहणीय इति विषये ज्ञानम् अपेक्षते। उच्यते च कन्या पितृत्वं खलु नाम कष्टम्। अतः कन्या पिता उपयुक्त वयसि उपयुक्त पात्राय स्वकन्यां प्रदाय आनन्दितो भवति। यथा कश्चित् जनः स्वसविधे वर्तमानं न्यासं समर्प्य भारमुक्तः सन् आनन्दम् अनुभवति, तथैव कन्यापिता अपि स्वकन्यां सत्पात्राय प्रदाय अतीव आनन्दम् अनुभवति। कन्या एव परकीयः अर्थः। परकीयस्य अर्थस्य परस्मै निवेदनमेव समीचीनम्। अतः उच्यते अर्थो हि कन्या परकीयमेव तामद्य सम्प्रेष्य परिगृहीतो जातो ममायं विशदः प्रकामं प्रत्यर्पितन्यासैवान्तरात्मा। एवं कन्यादानस्य सत्यपि नियमे उपयुक्तम् अर्थिनं विना कन्यादानं न करणीयम्। उच्यते च महाकविना अजाचितारं नहि देवमद्रिः सुतां प्रतिग्राहयितुं सशाकः अभ्यर्थना भंग भयेन साधु अर्माध्यस्थमिष्टेऽप्यवलम्बतेऽर्थे। महाभारते उच्यते अजाचितानि दयानि सर्वद्रव्याणि भारत अर्णं विद्या तथा कन्या अनर्थिभ्यो न दीयते। पुनश्च जस्मै कस्मै अप्ये अर्थिने योग्या कन्या न हि प्रदेया योग्यं योग्येन योजयेत् इति नैषधकारस्य वचनम् अनुसृत्य कन्यादान विधेया। अस्मिन् विषये कालिदासस्य उक्तिः अपि प्रणिधानयोग्या। त्वमर्हतां प्रागसरः स्मृतास्ति नः शकुन्तला मूर्तिमती च सत्क्रिया समानयं स्तुल्य गुणं वधूवरं चिरस्य वाच्यं नगतः प्रजापतिः। अत्र राजा दुष्यन्तः योग्यपात्राणां मध्ये अग्रगामी तथा प्रशंसनीयः, शकुन्तला च सत्क्रियायाः मूर्तिमती अवतारिणी। यथा दुष्यन्त तथा शकुन्तला अनयोः समन्वयं संस्थापयन् प्रजापति ब्रह्मा कदाचित् निन्दनीयः न भविष्यति, अपितु सर्वकालं यावत् प्रशंसनीय भविष्यति। वैवाहिक कर्मणि माता पितरौ उभयोः मातुः पितुश्च उभयोः मतः अपि ग्रहणीयः। न केवलं पितुः अथवा मातुः, विशेषतः कन्या विवाह प्रसंगे पितुः सम्मते अपि मातुः इच्छायाः प्राधान्यम् अस्माकं समाजे प्रदीयते। अतः उच्यते शैलः संपूर्ण कामोपि मेना मुखम उदैक्षत प्रायेण गृहिणी नेत्राः कन्यार्थेषु कुटुम्बिनः। संतानानां स्वेच्छया विवाह नैव करणीयः। गान्धर्वरीत्या विवाह बहुविवाहश्च श्रोत्रियादीनां पक्षे कर्तव्यः, न तु अन्येषां। तत्तु प्राचीनकाले आसीत्। उच्यते च राजानो बहुवल्लभाः। अतः राजवंशीयानाम् एकाधिकपत्नीग्रहणं शास्त्रसम्मतं न तु सर्वेषां। राजकुमाराः राजकन्यादयश्च स्वेच्छया गान्धर्वविधिना पाणिग्रहणं कृत्वा एव परवर्तिनि समये गुरुजनैः अनुमोदिताः भवन्ति। एतदपि उच्यते कालिदासेन शाकुन्तले परिग्रह बहुत्वेपि द्वे प्रतिष्ठे कुलस्य मे समुद्र रसना चोर्विं सखिंच जुवयोर्यं किंच गान्धर्वेण विवाहेन बहवो राजर्षि कन्यकाः श्रियन्ते परिणीतास्ता पितृभिश्चाभिनन्दिताः। गुरुजनानाम् अनुमोदनेन आशीषेण च सन्तानानां दाम्पत्य जीवनं सततं मधुमयं स्यात्। एतदर्थं सकल सन्तानानां मातापित्रोः
मनोभीष्टानुरूपं कन्यां वरं च ग्रहणीयम्। नगाधिराजः हिमालयोऽपि पितॄणां मानसिकन्यां मुनीनामपि माननीयाम् आत्मानुरूपां मेनां सुकुलस्य स्थितये वेदोक्तविधिना परिणतवान् इति पूर्वं मया उक्तम्। एवं च रघुवंश महाकाव्ये अपि उच्यते तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बित फलैकालं सनिनाय मनोरथै सह धर्मचारिणी संयोगः विवाह इति उच्यते। अनेन संस्कारेण गार्हस्थ्य जीवनं परिपाल्यते। विवाह संतानकामाय प्राकृतिक सुखाय धर्म संपादनाय च भवति। गृहस्थाश्रमस्य कृते अस्य संस्कारस्य सातिशयं महत्त्वं विद्यते। अतः सदैव विवाहस्य आदरः अस्माकं भारतीय ज्ञान परम्परायां परिदृश्यते। प्रणयिन्याः पत्न्याः सामान्य वचनेन पतिप्राणः उज्जीवितः जायते। इन्द्रियाणि सन्तोषं समधिगच्छति च। भवभूतेर्भाषया म्लानस्य जीव कुसुमस्य विकासनानि संतर्पणानि सकलेन्द्रिय मोहनानि एतानि ते सुवोचनानि सरोरुहाक्षि कर्णामृतानि मनसश्च रसायनानि। मानवस्य विकासाय पशुपालन कृषि वाणिज्य आदीनां समुन्नतये मूल कारणं विवाह आसीत्। वैवाहिक संस्कारः मानव जीवने एकं महान्तं सामाजिकं परिवर्तनं सृजति। विवाहे पति ज्ञाति परिवाराणां समाजस्य च कल्याणनिमित्तम् इच्छापूर्वकम् आत्मसमर्पणं सर्वेषामेव कर्तव्यम्। एतदर्थं संस्कृत साहित्ये विशेषतः कालिदास साहित्ये नैकाः सुनीतयः प्रतिपादिताः सन्ति। सुनीतीनां ये आसां सुनीतीनां सम्यक् परिपालनं यदि जनाः करिष्यन्ति तर्हि अवश्यमेव गार्हस्थ्याश्रम मधुमयः भवेत् इति मनीषिणां मतं। प्रतिपादितासु नीतिषु प्रथमः तावत् पाणिग्रहण नीतिः। जतो हि कीदृशी कन्या विवाहयोग्या कीदृशः पात्रश्च विवाहयोग्यः अस्मिन् विषये नैकेषां जनानां सन्देहः परिवर्ति। अतः सर्वादौ एव परिग्रह विषय विचार्य जे खलु सज्जनाः भवन्ति विकासशीलाश्च जायन्ते तेषां तु अन्तःकरण प्रवृत्तयो एव विषयस्मिन् प्रमाणम्। महाकवि एतदपि स्पष्टयति असंशयं खत्र परिग्रह क्षमा जदार्जमस्यामभिलाषि मे मनः सतां हि सन्देह पदेषु वस्तुषु प्रमाणमन्तःकरणं प्रवृत्तयो इति शाकुन्तले दुष्यन्तमुखेन उच्यते। अत्र दुष्यन्तस्य शकुन्तला विवाहयोग्या न वा इति विषये दुष्यन्तस्य मुखेन महाकविना उच्यते यत् इयं शकुन्तला निश्चयरूपेण क्षत्रियस्य विवाहयोग्या भवति। यतः पूर्ववंश सम्भवस्य मम आर्यजनोचितं मनः अस्याम् आकृष्टं भवति। सन्देहास्पदेषु विषयेषु सज्जनानां मानसिकी प्रवृत्तिः एव प्रमाणं स्वतः भवति। अत्र तु दुष्यन्त इव राजर्षि अथवा सज्जनः जे जः भवति असौ सो प्रमाणम् अन्तःकरण प्रवृत्तिमेव मान्यते। अर्थात् मनः अस्याम् आकृष्टं भवति। सन्देहास्पदेषु विषयेषु सज्जनानां मानसिक प्रवृत्तिः प्रमाणम्। अर्थात् कर्तव्येषु साधूनां मन एव प्रमाणम्। कौरवः अहं साधु एव मनश्च मे शकुन्तलां प्रति जाति अतः सा मे ग्राह्या। सच्चरित्रवान् जितेन्द्रियः जनः सर्वदा चंद्र सूर्ययोः इव। चंद्रः यथैव केवलं कुमुदानि विकासयति न तु पद्मानि। सूर्यः केवलं पद्मानि प्रस्फुटयति न तु कुमुदानि। अतः जितेन्द्रियाः जनाः सर्वस्मिन् समये परदार संस्पर्श विषये विमुखाः सन्ति। एतदेव प्रकाशयितुं कामः महाकविना उच्यते कुमुदान्येव शशाङ्कः सविता बोधयति पंकजान्येव वशिनां हि पर परिग्रह संश्लेष पराङ्मुखी वृत्तिः। अस्मात् दुष्यन्त जितेन्द्रियः अतः परदार ग्रहणं सः न कदापि न करिष्यति इति अत्र आशयः।
एवं जितेन्द्रिय जनस्य बहुस्वपि दारेषु समदृष्टिः विशेष्यते समान दृष्ट्या दर्शनेन अनेन कुलस्य संयत प्रणयस्य च यथार्थता अवश्यमेव स्यात् इति उच्यते। एतदपि प्रतिपादयितुं कामः काश्यपमुखेन महाकविना उच्यते यत् अस्मान् साधु विचिन्त्य संयमधनान् उच्चै कुलञ्चात्मनः त्वयास्या कथमप्यबान्धवकृतं स्नेह प्रवृत्तिं च तां सामान्य प्रतिपत्तिपूर्वकं यं दारेषु दृश्या त्वया भाग्यायत्तमतः परं न खलु तत् वाच्यं वधूबन्धुभिः। जानन्ति भवन्तः कालिदासस्य सर्वस्वम् अभिज्ञान शकुन्तलं नाकाव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला तत्रापि चतुर्थे अंके यत्र जाति शकुन्तला तत्रापि चतुर्थे अंके तत्र श्लोक चतुष्टयमिति प्रसिद्धमुक्तिः अस्ति। विवाहात् परं कन्यायाः सर्वविधं सुखं सौभाग्याधीनम् अस्ति यतो हि कन्या स्वपतिसकाशात् एव वीररमणीनाम् अग्रे तिष्ठति पुनश्च स्वतनय सकाशात् एव वीरपुत्रस्य जननी इति कथ्यते वीरप्रसविनी। मालविकाग्निमित्रे यथार्थेन उच्यते भर्ता से वीरपत्नीनां स्वाघ्यानां स्थापिता धुरी वीरसुरीति शब्दोऽयं तनयात्वामुपस्थिति। सम्प्रति प्रायशः गृहिण्यः विवाहानन्तरमपि पितृगृहम् आश्रयन्ति किञ्च स्वपितुः मातुश्च कथामाध्यमेन अपि कुमार्गेण परिचालिताः सन्तः तत्रैव आश्रयन्ति। अनेन प्रायशः अनर्थः संजायते पतिगृहेषु। पतिगृहे नारीणां दास्यत्वमपि श्रेयः इति अस्माकं ज्ञानपरम्परा कथयति। अतः विवाहिता पतिमती युवती बहुदिनं यावत् स्वपतिगृहे न तिष्ठति इति अस्माकं गुरु वराह प्रोफेसर स्वतपति महाभागा पूर्वम् उक्तमेव। अन्यथा जनाः सतीमपि तां युवतीम् असतीरूपेण आशङ्कते अस्मात् कारणात् तस्याः युवत्याः आत्मीयाः तां प्रियाम् अप्रियां वा भर्तुः सविधे स्थापयितुं वाञ्छन्ति। यथा सतीमपि ज्ञान्ति कुलैकसंश्रयां जनोऽन्यथा भर्तुमतिं विशङ्कते अतः समीपे परिणेतुरिष्यते प्रिया प्रिया वा प्रमदा स्वबन्धुभिः। भारतीय ज्ञान परंपरायां देवी पार्वती सती नारीणां निदर्शनम् इति उच्यते। सती नार्यः स्वपति निन्दां कदापि न कुर्वन्ति न सहन्ते च। साधुच्यते कालिदासेन अथापमानेन पितुः प्रयुक्ता दक्षस्य कन्या भवपूर्व पत्नी सती सती जोग विसृष्ट देहा तांजन मने शैल बधुं प्रपद्ये। सती नार्य सर्वदा पति प्राणा भर्तुः सेवया एव नारीणां सद्गतिः। उच्यते च तुष्टे भर्तरि नारीणां सन्तुष्टा सर्वदेवता। यथा महानद्यः क्षुद्र नदीनां जलमपि पतिरूपं समुद्रं प्रापयन्ति तथैव भर्तृवत्सलाः नार्यः सपत्न्या सह अपि पतिं सेवन्ते। पतिपक्षेणापि पतिं सेवन्ते भर्तृवत्सला साध्व्याः अन्य सरितामपि जलं समुद्रगाः प्रापयन्ति उदधिम्। एवं अनुरूपमुक्तिः शाकुन्तले अपि दृश्यते। पतिगृहे गुरुजनान् प्रति शकुन्तलायाः कीदृशः व्यवहारः श्लाघ्य प्रशंसनीय प्रदर्शनीयः वा अस्मिन् प्रसंगे काश्यपमुखेन महाकविना उच्यते। शुश्रूषस्व गुरुन् कुरु प्रिय सखी वृत्तिं सपत्नी जने भर्तुर्विप्रकृता पिरोषणतया मास्म प्रतिपं गमः भूयिष्ठं भवदक्षिणा परिजने भोगेषु नोच्छेकिनी जानतेवं गृहिणी पदं युवतयो वामा कुलस्याधयः। अत्रापि कीदृश्यः युवतयः गृहिणी पदवाच्या भवन्ति। अस्मिन् प्रसंगे शकुन्तलां प्रति काश्यपस्य उक्तिः अस्ति। हे शकुन्तले त्वं यदा पतिगृहं प्राप्स्यसि तदा तत्रत्यानां गुरुजनानां सेवां कुरु। यास्तव सपत्न्यः सन्ति तत्र तासामपि सविधे प्रियसख्याः व्यवहारं प्रदर्शय। केनापि कारणेन यदि तव स्वामी
क्रुद्धवशतः त्वां किमपि कथयिष्यसि तदा त्वं रोषणतया तस्य किमपि प्रतिकूलं नाचर। जे तव परिजनाः सेवकाः भृत्याः वा स्युः तेषां कृते त्वं नितराम् उदारा भव। पुनश्च राजकीय भोगवैभवे उन्मत्ता कदाचित् मा भव। एवं यदि काचित् कन्या आचरति तर्हि सा गृहिणी उपयुक्त गृहिणी पदवाच्य भवितुम् अर्हति, किन्तु अस्य याः विपरीताचरणं कुर्वन्ति ताः सर्वाः युवतयः कुलस्य आधिस्वरूपाः कलङ्कस्वरूपाः वा भवन्ति इति अत्र अभिप्रायः। अतः त्वं यथा सुगृहिणी भविष्यसि तदर्थम् अवश्यं मम उपदेशं परिपालय। स्वामिनः प्रशंसनीय गृहिणी स्थाने अभिषिक्ता सती तस्य च बहुविधैः ऐश्वर्यमण्डितैः कार्यैः व्यापृता सती तथा च यथा प्राची दिक् पवित्रम् अर्कं प्रसूते तथैव पवित्रवन्तं तनयम् एकं प्रसूय तत्स्नेहेन नितरां समाकृष्टा सती विवाहिता कन्या मातृपितृ विरहजनितं शोकं न चिन्तयिष्यति। यतोहि पतिगृह गमनानन्तरम् अवश्यं कन्यायाः मनः परिवर्तनं दुःखं वा जायते। कविना उच्यते अभिजनवतो भर्तुः श्लाघ्ये स्थिता गृहिणी पदे विभव गुरुभिः कृत्यैः स्तस्य प्रति क्षणमाकुला तनयमचिरात् प्राची वार्कं प्रसूय च पावनं मम विरहजां न त्वं वत्से शुचि गणयिष्यसि। तदा विवाहिता कन्यायाः पित्रालयं प्रत्यागमनस्यापि निर्दिष्ट समय विशेषः स्यात्। अस्माकम् आचार्यवरः यथा पूर्वं निर्दिष्टं पूर्वम् उक्तं कदा विवाहित कन्यायाः पते स्वगृहम् आगन्तव्यं कथं वा आगतव्यं तस्मात् निर्दिष्टं समयात् प्रागेव पित्रालयस्य आगमनं न कर्तव्यम्। एतदपि स्पष्टीकर्तुं शकुन्तलायां काश्यपस्य उक्तिः अस्ति भूत्वा चिराय चतुरन्त महिष पत्नी दोष्यन्ति मप्रति रथं तनयं निवेश्य भर्त्रा तदर्पित कुटुम्ब भारेण सार्धं शान्ते करिष्यसि पदं पुनराश्रमेऽस्मिन्। अर्थात् त्वं बहुदिनानि यावत् पृथिव्याः पत्नी भूत्वा अजातशत्रुं पुत्रं राज्ये अभिषिच्य तथा च तस्मिन्नेव तनये कुटुम्बानां भरणपोषणभारं समर्प्य भर्त्रा दुष्यन्तेन सह अस्मिन् शान्ते आश्रमे पदार्पणं करिष्यसि। तेन च परिणतवयसि आरण्यकव्रतम् अत्र आश्रमे आचरिष्यसि। यद्भवतु नाम निष्कर्षेण रूपेण कथयामि। शरीरस्य वंशस्य च उभयोः संरक्षणाय अस्माकं भारतीय ज्ञानपरम्परायां गृहस्थाश्रमस्य व्यवस्था विहिता बहुपूर्वं प्राचीनकालात्। पाणिग्रहण समयानन्तरं पाणिग्रहणं समनन्तरं गृहस्थः गृहस्थधर्मम् अनुसरति गृहस्थधर्मान् अनुसरति गृहे तिष्ठति इति गृहस्थस्य गृहस्थ आश्रमः अयं सर्वेषु आश्रमेषु श्रेष्ठः इति प्रतिपादनं शास्त्रकारैः भवति। धर्मस्य उद्देश्यं समाजधारणं तथा समाजधारणार्थं गृहस्थ एव अधिकाधिकं परिश्रमं कुरुते। कालिदास कृते रघुवंशे रघु कौत्सं कुशलं पृच्छन् वृते कालो हृदयं संक्रमितुं द्वितीयं सर्वोपकारक्षम माश्रमं ते। जतो हि यावन्तश्च सुखोपभोगाः अभिलषिता मनुष्यस्य तेषां सर्वेषां यथावत् अनुभवः अनुमतः अस्मिन् एव आश्रमे जायते। अत्रैव विवाहबन्धने प्रविश्य स्त्रीसुखम् आस्वाद्य पुत्रादीन् उत्पाद्य तान् इन्द्रिय विषयान् उपभुज्य च आत्मा सन्तोषयितव्यः। किन्तु एतत् सर्वं न अनिर्बन्ध्यम् उपभोक्तव्यम् अपितु समाजहितस्य अविरोधेन साधयितव्यम् इति शास्त्रकारैः उपदिष्टम्। तदर्थम् एतादृशानि कर्तव्यानि विहितानि येन तादृशं समाजहित साधनम् अनायासेन सम्पद्यते। महाभारते गृहस्थस्य कर्तव्यानि एकेन श्लोकेन यथार्थेन एव उपवर्णितानि। धर्मगतं प्राप्य धनं जजेत् तद्यात् सदैवातिथीन् भोजयच्च अनाददानश्च परैरदत्तं सैषा गृहस्थ उपनिषत् पुराणी।
प्रवक्ता पुराणी यद्भवतु नाम नत्रैव अहं मम वाणीं विरवामि सर्वान् अन्तिमे सर्वान् पुनः पुनः नमस्कृत्य सर्वान् धन्यवादान् व्याहर्य विरवामि स्तरात्। जयतु भारतं, जयतु संस्कृतं, जयतु व्यासायन परिवारः। अस्तु, धन्यवादाः आचार्याः। भवन्तः सम्यक् रूपेण कालिदास कृतौ तत्र गृहस्थाश्रमस्य का उपयोगिता अस्मिन् विषये सम्यक् उक्तवन्तः। तत्र चतुर्षु आश्रमेषु कथं गृहस्थाश्रमः श्रेष्ठः, तत्र प्रति आश्रमे मनुष्याणां कर्तव्यं किं किम् अस्ति अस्मिन् विषये भवन्तः सम्यक् स्मारितवन्तः। अपि च विवाहस्य उद्देश्यं, विवाहार्थं कथं जे तावत् इदानीं जनाः तत्र अभिभावकानाम् अनुमतिं न नीत्वा विवाहं कुर्वन्ति स्वेच्छया, तेषां का गतिः भवति अस्मिन् प्रसङ्गे तत्र भवन्तः सम्यक् उक्तवन्तः। अस्मिन् प्रसङ्गे अपि कालिदासस्य नाटके अभिज्ञान शकुन्तलम् इति नाटके तत्र वयं पश्यामः, यतोहि यदा शकुन्तलां परिणीतवान् दुष्यन्तः, तदा स दुष्यन्तः कर्णस्य अनुमतिं न नीतवान्। इति हेतोः दुर्वाससः अभिशापः तस्य उपरि आगतः। दुर्वाससः अभिशापस्तु शकुन्तलायाः कृते आसीत्, परन्तु तस्य फलं प्राप्नोति दुष्यन्तः। कथमिति चेत् न तत्र राजा भूत्वा यदि सामाजिकं कर्तव्यं स न पालनं करोति तर्हि स अवश्य अपराधी भवति। तथैव एवं प्रकारेण तत्र अभिभावकस्य आज्ञा वा अनुमतिं विना ये तावत् विवाहादिकं कुर्वन्ति तेषां का गति भवति, भवन्तः वयम् इदानीं सामाजिकमाध्यमेन दूरदर्शनेन वा सर्वत्र वयम् इदानीं पश्यामः। तत्र अस्माकं भारतीय संस्कृतौ तत्र एकपतिव्रतश्च सदैव प्रशंसनीयः वर्तते। अस्मिन् प्रसङ्गे कुमारसम्भवात्, मेघदूतात्, रघुवंशतः तत्र उदाहरणानि अत्र उपस्थाप्य भवन्तः सम्यक् आलोचितवन्तः। पुत्रस्य प्रयोजनं किम् अस्मिन् प्रसङ्गे तत्र मनोः वचनं, तत्र रामायण महाभारतस्य वचनं पुत्रार्थे क्रियते भार्या, एवं प्रकारेण सर्वं भवन्तः उक्तवन्तः। अस्माकं पितृपुरुषाणां उद्धर्तुं वंशे पुत्रस्य प्रयोजनं कथं विद्यते, तत्र शास्त्रकाराः अस्मिन् विषये किं किं कथितवन्तः अस्मिन् प्रसङ्गे भवन्तः उक्तवन्तः। पुनश्च तत्र पतिगृहे विवाहितायाः कन्यायाः किं कर्तव्यं, यथा परिशेषे भवन्तः उक्तवन्तः शुश्रूषस्व गुरुन् कुरु प्रियसखी वृत्तिं सपत्नी जने। एवं प्रकारेण तत्र कर्णस्य यः उपदेशः वर्तते अभिज्ञानशकुन्तलं नाटके। अपि च तत्र विवाहस्य वस्तुतः लक्ष्यं किं, तत्र वंशरक्षणं, शारीरिकसुखप्राप्तिः, एवं प्रकारेण यद् लक्ष्यं वर्तते तत् सर्वं कथं कालिदासः स्वस्य काव्ये उपस्थापितवान् अस्मिन् विषये भवन्तः अत्र सम्यक् उपस्थापितवन्तः। मन्ये अत्र ये सर्वे अद्य उपस्थिताः सन्ति तेषां कृते महान् लाभः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। अस्तु, भवतां कृते अहं व्यासश्रीपरिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। इदानीं धन्यवादस्य कालः। अस्मिन् कार्यक्रमे अहं पश्यामि बहवः विद्वांसः तत्र संयोजिताः सन्ति। आनन्दी नागसेपं मन्यत मणिपुरतः, अरविन्द तिवारी महोदयाः, अतनु आढ्य महोदयः रायगंज विश्वविद्यालयात्, बादल देवशर्मा शोधछात्रः, विवेकानंद सेठी, विश्वनाथ महातो यस्तु दिल्लीतः रेकॉर्डिंग इत्यादिकं कार्यं करोति,
अस्माकं आचार्यः धनञ्जय भंज महोदयः, डॉक्टर देवाशीष पाणिग्राही, डॉक्टर सुनेली दे महोदयः, तत्र गंगाधर मेहर विश्वविद्यालयतः, खड़गपुर महाविद्यालयतः डॉक्टर जगमोहन आचार्य महोदयः, फरीदा मोल्ला, सबंग महाविद्यालयतः गगन चंद्र दे महोदयः, झारखंडतः गतिकृष्ण पाणिग्राही महोदयः, तत्र हरिश्चंद्र होत्रिपादाः, केरलतः नारायणन नंबोदरी महोदयः, प्रफुल्ल कुमार साहू, असमतः रुणिमा शर्मा महोदयः, मातृकल्पः सावित्री सत्पथी महोदयः, शिश मोहम्मद, सुनंदा दे, सुशीला देवी, अपि च अस्य कार्यक्रमस्य ये भवन्ति निर्देशकाः, तत्र उमाकान्त पंडा महोदयः अपि अत्र अस्मिन् कार्यक्रमे संयोजिताः सन्ति। सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अपि च आगामिनि भानुवासरे अस्माकं कार्यक्रमस्य विषये यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरोधे अस्माकं समन्वयक महोदयान् ते कृपया अत्र उपस्थापयन्तु। आचार्य। धन्यवादः प्रशांत कुमार महला महोदयः। अस्माकं लक्ष्मीकान्त स्तरंगी महोदयेनापि सम्यक्तया एव विषयः उपस्थापितः, अतः धन्यवादं वितरामः। आगामिनि भानुवासरे अस्माभिः पण्डिचेरीतः चक्रधर बेहरा महोदयः सम्प्रार्थिताः। ते तु स्वकीयं विषयम् उपस्थापयिष्यन्ति, कालान्तरे वयं ज्ञापयामः। इदानीं शान्तिपाठस्य कालः। तु उमाकान्त पंडा महोदय सम्प्रार्थन्ते शान्तिपाठे एवं संयुक्तः भवन्तु। आगामिनी वासरे माने सोमवासरे मंगलवासरे बुधवासरे च ज्योतिषशास्त्रम् आधारीकृत फैकल्टी डेवलपमेंट कार्यक्रम अस्माकं महाविद्यालये भविष्यति। लिंक अपि मया प्रदत्तं। ये इच्छन्ति साक्षात् त्रिवादने अपि संयुक्तः भविष्यन्ति। सर्टिफिकेट प्रदास्यते, फ्री रजिस्ट्रेशन। कदा भविष्यति? त्रिवादने सर, ऑनलाइन मध्ये व्यासश्री मध्ये। हाँ, त्रिवादनात् चतुर्वादनं यावत्। अस्तु अस्तु। लग्नफल विचार, कुजदोष विमर्शः और गृहस्थ दाम्पत्य सुख विमर्शः विषयत्रयमस्ति। विद्वांसः एव कथयिष्यन्ति। अस्तु, उमाकान्त पंडा महोदय सम्प्रार्थ्यन्ते, तत्र कार्यक्रमम् अग्रे सारयन्तु। श्री गुरुभ्यो नमः। हरि ओम। ओम असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मामृतं गमय। ओम तभो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। वयं तावत् विश्वकल्याणार्थं प्रार्थनां करिष्यामः। सर्वे